सर्वे अद्य आश्विनमासे शुक्ले पक्षे प्रतिपदायां तिथौ श्री व्यापार वृद्धि करण लक्ष्मी सहित गणेश पूजन दुर्गा पूजन आवायाम हवन आवायाम पूजाम ओम महागणपति ओम कुबेर व्यापार वृद्धि महालक्ष्मी प्राप्ति हेतु चाहम करिष्ये। ओम विघ्नेश्वराय वरदाय श्रद्धाय लंबोदराय सकलाय जगदिताय नागाननाय विभूषिताय गोविंदाय महाकाय प्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। श्रीमन् महागणाधिपतये नमः। ओम महा श्री गणेश महागणाधिपतये नमः। ओम इदं स्नानं श्रीमन् महागणाधिपतये नमः। हेमक्षदं श्रीमन् महागणाधिपतये नमः। ओम फलवस्त्रादिदक्षिणायां श्रीमन् महागणाधिपतये नमः। ओम फलवस्त्रादि दक्षिणायां श्रीमन् महागणाधिपतये नमः। ओम त्रिदलं त्रिगुणाकारं त्रिनेत्रं त्रियायुधं त्रिजन्मपापसंहारकारणं एतानि श्रीमन् महागणाधिपतये नमः। एतानि गन्धपुष्पधूपदीपितां पूजधावाग्नां श्रीमन् महागणाधिपतये नमः। इदमात्मन्यं महागणाधिपतये नमः। एक पुष्पांजलि श्रीमन् महागणाधिपतये नमः। ओम विघ्नेश्वराय।